ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे साक्षात् कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। गतवर्गे किं दृष्टवन्तः? अन्तस्थ वर्णेषु यकारादि धातूनां पकारादि धातूनां रेपादि धातूनां च तुमरन्तरूपाणि दृष्टवन्तः किल? य व र मकारान्त धातूनां मकारादि यकारादि धातोः रूपाणि अनन्तरं रेपादि य र ल। इदानीं लकारादि धातूनां तुमनन्तरूपाणि द्रष्टव्यानि। लकारादि क्षम्यतां लकारादि धातूनां रूपाणि द्रष्टव्यानि। य र यकारादि धातवः समाप्तः रेपादि अपि। इदानीं लकारादि लक्ष् इति धातुः वदतु कस्मिन् गणे वर्तते? धातुं दृष्ट्वा एव वक्तुं शक्यते कस्मिन् गणे वर्तते इति। वदतु which gana the dhatu is? 10th gana 10th gana दशम गण चुरादि गणे एव वर्तते। अतः रूपं किं? लक्षयितुं चुरादि गण धातवः निजन्त धातवः अनेकाच धातवः न तु सर्वेभ्यः धातुभ्यः निच् प्रत्ययः भवति। तत्र चुरादिगणे केचन धातवः सन्ति तेभ्यः निच् न भवति। प्रायेण सर्वेभ्यः धातुभ्यः निच् प्रत्ययः भवति। निच् प्रत्ययं योजयित्वा नूतन धातुः सिद्ध्यति, तस्य रूपं भ्वादिगण धातुवत् भवति। वयं जानीमः एव। प्रायेण सर्वेभ्यः धातुभ्यः निच् प्रत्ययः भवति। अतः अत्र लक्षपि चुरादिगणे वर्तते। निच् प्रत्ययं योजयित्वा लक्षि
लक्ष्ये लक्षय लक्षयितुम् इटमपि भवति तुमन् प्रत्ययस्य तेन लक्षयितुम् इति रूपं तद्वत् लङ् अपि कुत्र वर्तते लङ् गुरुजी मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं लङ्घनं क्रॉस ओवर जंपिंग तदपि क्षम्यतां तत् न तु चरदिगणे लङ्घितुं लङ्घय मूकं करोति वाचालं पङ्कुं लङ्घयते तत्र लङ्घयते इति कासटिव् निजन्तरूपं लङ्घयते कास्ट् किन्तु लङ् इति धातुः लङ्घितुम् एव इति रूपं चुरादिगणे न वर्तते चिन्तयामि लङ् धातु लङ्घते लङ्घते इत्युक्ते कुत्र वर्तते तस्य लट् रूपं लङ्घते स्तोत्रे एव वर्तते किल लङ्घते लङ्घयते लङ्घन्ते इत्युक्ते कस्मिन् गणे वर्तते लङ् फर्स्ट और सिक्स्थ प्रथमगणे एव वर्तते भ्वादिगणधातुः एव भवतु लप् धातुः लप् तदपि लपति लपतः लपति भ्वादिगणे अथवा सुधादिगणे सेट् द्रष्टुं शक्यते पकारान्त धातुः सेट् तत्र अनिट् आवल्यां न उक्तं पकारान्त लप् धातुः अत्र सेट् एव लपितुं प्रलपितुं चिन्ता विलापरहितं विलापनमस्ति किल विलपितुं सा तितिक्षा निगद्यते विवेकचूडामण्याम् आचार्येण उक्तं सकलं सर्वदुःखानाम् अप्रतिकारपूर्वकं चिन्ता विलापरहितं विलाप विलापनं lamenting munumunuttan as Swamiji says always murmuring no lamenting no lamentation भवतु लम्ब धातु धातोः औपदेशिक रूपं लबि लबि इति धातुः तत्र किं भवति लबि लम्बितुं लम् इति धातुः तेन नुम् भवति लम् अपदान्तनकारस्य अनुस्वारादेश अनुस्वारस्य परसवर्णः लम् लम्बितुम् आलम्बनम् अस्ति किल आलम्बनं सपोर्ट शास्त्र वेदान्त शास्त्राणां विषये शङ्करः एव आलम्बनम् शङ्कराचार्यः एव आलम्बनम् भाष्यकारेण शङ्कराचार्येण यत् भाष्ये उक्तं तदेव आलम्बनं भवति लम्बनम् आलम्बनं सपोर्ट लब् धातु कस्मिन् गणे लभते लभेते लभन्ते गादिगण तस्य तुमलन्तरूपं लब्धुम् लब्धुम् इति रूपम् अस्ति लब्धुम् कथं लब्धुम् इति रूपं बकारस्य तत्र जश् अन्तस्य परस्य तवर्गस्य धत्वं दकारादेशः अनन्तरं जष्टुं तु तेन लब्धुं लब्ध्वा कथञ्चित् विवेकचूडामण्यमस्ति लब्ध्वा लब् प्लस् त्वा लब्ध्वा लब्ध्वा कथञ्चित् नरजन्म दुर्लभं तत्रापि पौरुषम् इति उक्तमस्ति पुंस्त्वं लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः लभन्ते गीतायामपि लभन्ते अस्ति भवतु लिक् धातु लिखति लिखतः लिखन्ति इति रूपम् अतः कुत्र वर्तते कस्मिन् गणे तुदादिगण एव लेखति इति क्रियापदं नास्ति रूपं नास्ति लेखति इति रूपं नास्ति एव लिखति एव अतः परः शप् न भवति इत्युक्ते भवादिगणधातुः भवितुम् अर्हति अतः कस्मिन् गणे वर्तते तुदादिगणे एव यदि दिवादिगणे वर्तते तर्हि लभ्यते इति रूपं भवति तत्तु न रूपं लभते एव किल अतः सारी लिक् धातु लिख्यते इति रूपम् अतः चुरादिगणे लिखति इति रूपं तु वयं जानीमः लिखति
अतः लिक् प्लस तुमुन् तेन चेत् धातुः लेखितुं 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 टु रैट् लेखितुं लिक् धातु लिक् धातोः लेडुं लेडुं यथा रुक् धातु रोडुं लिक् धातुः हकारादि हकारान्त धातुः जलिपरे दत्वादेशः भवति किल मधुलिट् पूर्वं दृष्टं मधुलिट् मधुलिक् लिक् प्लस लिक् इत्युक्ते टु लिक् मधुलिक् मधुं लिक् प्लस तिप् अदादिगणे वर्तते लिक् प्लस तिप् किं रूपं तिप् प्रत्यये परे सार्वधातुक पित् प्रत्यये परे पदायाः गुणाङ्गकार्यं भवति तेन लेक् प्लस ति लेडि हकारस्य डकारादेशः भवति अनन्तरम् अत्र अस्यापि दकारः दश्यन्तः परः अनन्तरं तुत्वं कृत्वा ढि डकारस्य डकारे परे अस्य डकारस्य लोपः भवति लेढी लेडी इति ड्रिङ्क् सक्स् प्रथमपुरुष एकवचनं लट् रूपं लेडी मधुलिट् लेडी शिशुः लेडी न तु एल्ईडी वै नाट् दट् लेडी लेडी लेडुम् इति रूपम् अनिट् एव रुक् धातु रोडुम् लिक् धातु लेडुम् लूञ्च् इति धातु अस्ति नवमगणे क्रियादिगणे लून् लुनाति लुनीतः लुनन्ति इति रूपम् सेट् लू प्लस इतुं किं रूपम् लवितुं लू लो भवति अङ्गकार्यं कृत्वा अनन्तरं सन्धिकार्यं लव् प्लस इतुं लवितुं टु कट् छेदने लोक् आत्मनेपदी धातु लोक्यते लोकते लोकेते लोकन्ते सेट् अवलोकनम् Guruji, atra that uv adesha and that is not for ukara. which one So like here we did normal angakarya guna and then sandhi, but yes that uv adesha which we saw in pratyaya ajadi pratyaye pare right okay very good question lu plus tum itum yes ajadi pratyaya eva yes fine that's good ajadi pratyaye pare uvang adesha na bhavati va uvang adeshah 6477 anga guna anga ade karyam 6477 the सूत्र संख्या 6477 अंगकार्य सूत्रम 7384 उभयोः प्रसक्त्योः समानस्थले तत्र परस्य एव प्रसक्तिः भवति बलीयत्वात् तदेव बलीयः परसूत्रमेव बलीयत्वात् तस्य प्रसक्तिः अतः गुण अंगकार्यमेव भवति न तु 6477 later comes first serve okay that rule comes later therefore that has to be applied yes okay I write here uvang adeshah तथा गुणादेशः इत्येतयोः गुणादेशः एव भवति परत्वात् इत्युक्ते comes later understand follow the संस्कृतम् परत्वात् परसूत्रम् uvang adeshah is 6477
Gunadeshah is the Sutrapata 7384. So that will overrule. Hmm. Okay. Lok plus itum. Say it eva. Lokitum, avalokitum. Avalokiti, Avalokiteshvara. Buddhist god is the Avalokiteshvara. Yes. Loch. It's all taken from the Hindu Tantra only. Loch. Lochanam. Loch. Lochitum. Alochitum. It's in discuss. Alochitum. Alochitum. Do vichara. Alochanam. Lakaradi. Datavaha. Samaptaha. Vakaradi. Dataha santi. आगामी कक्षायां पश्यामः वकारादि धातूनां रूपम् इदानीं त्वा त्वा प्रत्ययविषये किं दृष्टवान् गतवर्गे तत्र केचित् विषय नियमाः सामान्यनियमाः दृष्टवन्तः ऊर्ध्वधातुः तत्तु मया उक्तं तस्य कथम् ऊर्ध्वधातोः ऊर्णवित्तम् ऊर्णयितम् इति रूपं न भवति उक्तं किल वाट्साप् मध्ये मया प्रेषितं किं तत् तत्र किं तत् पुनः एकवारं पश्यामि श्रीधातु तथा उगन्तधातु फॉलोड बाय कित् प्रत्यय तर्हि इट्टागमः निषेधः भवति किल यस् नो इट्टागमः न भवति सो निष्ठा प्रक्रियायाम् अस्माभिः दृष्टः इट् व्यवस्था तत्र पश्यतु श्रीधातुः तथा उक् अन्त उकन्त इत्युक्ते उ ऋ लृ उकारान्त उवर्णान्त ऋकारान्त लकारान्त धातुः नास्ति उवर्णान्त उ तथा ऋकारान्त ऋ इति अन्तधातूनां तथा श्रीधातोः अपि कित् प्रत्यये परे इट्टागमः निषेधः भवति इट्टागमस्य निषेधः भवति इट्टागमः न भवति अतः अत्र ऊर्णो इति धातुः अस्ति ऊर्णो प्लस् तम् यद्यपि गतवर्गे ऊर्णवित्तम् ऊर्णवित्तमिति रूपम् उक्तं तत् अनिष्टरूपम् अतः अत्र तुमनन्तरूपं तु सम्यक् एव ऊर्णवित्तम् इति तुमनन्तरं तत्तु न कित् किल तुम् प्रत्ययः न तु कित् अतः ऊर्णवित्तम् इति रूपं विकल्परूपम् ऊर्णवित्तम् इति ङित्तपक्षे यत् रूपम् अङित्तपक्षे ऊर्णवित्तम् इति अपि एतस्यापि रूपं तु सम्यक् एव तत्र दोषः नास्ति किन्तु त्वा प्रत्यये परे ऊर्णु प्लस् त्वा अस्मिन् उदाहरणे त्वा प्रत्यय कित् प्रत्यये परे उकारान्त धातुः अतः उगन्त धातूनां कित् प्रत्यये परे कित्वम् इट् नेगेटेड् अतः इट्टागमः भवति वा न भवति इट्टागमः न भवति एव तेन इटः निषेधः भवति इटः निषेधः तेन किं भवति इटागमः इस् नेगेटेड् अफ ऊर्णु प्लस् त्वा ऊर्णुत्वा तदेव रूपं किल तदेव रूपम् ऊर्णवित्वा इति रूपं नास्ति ऊर्णवित्वा इति रूपं नास्ति ऊर्णुत्वा इति एव रूपं ङित्तपक्षे
ङित्वा इत्येव अदादि ऊर्नु धातोः परः सेट् आदधातुक प्रत्ययः विकल्पेन ङित् भवति। अत्र Set nasti. सेट् अत्र I mean, sorry, are. Okay, sorry. सेट् इट्टागमः न भवति एव। हाँ. इट्टागमस्य निषेधः भवति किति प्रत्यये परे। आदधातुकस्य सेट् आदधातुक प्रत्यये परे ङित्वं विकल्प्यते। अतः एव तुमनन्तानां रूपद्वयं तुमनन्त तुमन् रूपद्वयम् अस्ति, किन्तु त्वा प्रत्ययविषये तत्र सेट् आदधातुक प्रत्ययः एव विकल्पेन ङित्, किन्तु अत्र इटागमः न भवति एव, अतः न सेट् किल। अनित्वात् अनित्वात् अत्र ङित्वपक्ष अङित्वपक्ष इति पक्षद्वयं नास्ति, एकम् एव पक्षः। इटः न भवति एव। ङित्वपक्षे अपि इटः न भवति, अनित्वपक्षे अपि इटः न भवति। कदा ङित्वम् अङित्वम् इति विकल्पः सिद्ध भवति? अदादि ऊर्नु धातोः विकल्प ङित्वं यदा सेट् आदधातुक प्रत्ययः परः भवति तदा एव किल। अत्र इटः न भवति एव। अत्र विकल्प ङित्वं भवति वा? न भवति, केवलम् एकमेव रूपम्। अतः एतद् रूपम् अशुद्ध रूपम्। ऊर्नुत्वा इति एव रूपम्, एकमेव रूपम्। अवगम्यते? Understand? Only one form. Two form is not possible. Why? Because two forms are possible only when it is followed by a set or the dhatuka pratyaya. When kit pratyaya follows, tva pratyaya or ta pratyaya, it is anit. It cannot take ittagama. Then how can it have two forms? Right? Therefore only one form, urnutva. तद्वदेव उदाहरणार्थम् अन्य उदाहरणम् ऊर्नु प्लस थ कित् प्रत्ययः सेट् भवति वा? न, अनिट्। अतः किं रूपम्? ऊर्नु ऊर्नुत ऊर्नुत इति रूपम्। रैट्? अंडर्स्टाण्ड्? ऊर्नु yes. This why you are saying pratyaya is set pratyaya? I mean, I didn't follow that. We only discuss for dhatu only to set or neat, right? So, Yeah, pratyaya dhatu is set or anit. That will, based on the ittagama, will be ordained to the pratyaya, not to the dhatu. Right? For the pratyaya to get ittagama, dhatu has to be set. Dhatu must be enjoying that property. Okay. When a dhatu is set, tell me. Valadi. When a dhatu, not pratyaya. Valadi adadhatukasya it agamaha bhavati. Yadi dhatuhu set bhavati. Kada dhatuhu set bhavati? Anitamsha. Yes, very good. Anitamsha should be anudata for it to be anit, I think. Yes. Anit, anudata, anitamsha of the dhatu. Anid, I mean, not anit, what is that? Anunasika, ananunasika, ach, swara of that. Right? So, the swara of that non-nasalized vowel is anudata, then the dhatu is anit. And here it is dhatu is aneka. Tattu ekach dhatoh vishaye eva. Atra urna iti anekach dhatoh set eva. No question. Tasyapi ittagama nishedha bhavati. Ukantat kiti pratyaya pare it agamaha
nishidyate. Therefore, itagama will not come for the pratyaya. Understand? Anid urno iti u nu iti kati swaraha santi dvau swaro किल द्वौ अचौ अच्वर्णौ स्तः धातौ धातौ अतः सेट् एव अनेकाच् धातुः सेट् एव किन्तु उगन्तधातोः विषये उक्तं चित् प्रत्यये परे इट् आगमः वलादि आदुधातुक प्रत्ययस्य न भवति negated, therefore will not come. Okay, understand Rajaji? Yes, Guruji. So therefore ऊर्णुत्वा अथवा ऊर्णुत दिक्ता प्रत्ययं योजयित्वा तद्वत् उदाहरणार्थ another example ऊर्णु प्लस शत्रन्त रूपं किं वदतु शत्रन्त विस्तारेण अस्माभिः दृष्टं दिस सेकंड कॉन्जुगेशन सार्वधातुक प्रत्यये परे शप् भवति शपः लुक् राइट ऊर्णु प्लस अत् शत्रु अत्र वदतु किं भवति ऊर्णु प्लस शत्रु ऊर्णु प्लस शत् I mean अत् ऊर्णुवत् अत्र ऊर्णु कः अस्ति परः अजादि प्रत्ययः अस्ति अत्र अनेकाच् धातुः संयोगपूर्वः अनेकाच् धातुः न तु असंयोग अतः यन् आदेशः न भवति उवङ् आदेशं कृत्वा ऊर्णुव् किल ऊर्णुव् ऊर्णुवत् इति रूपं राइट ऊर्णवत् ऊर्णुवान् ऊर्णुवन्तौ ऊर्णुवन्तः इति रूपम् अत्र अजादि प्रत्ययस्य अतः इटः न भवति भवतु ऊर्णु प्लस तवतु ऊर्णुतवत् ऊर्णुतवान् ऊर्णुतवन्तौ ऊर्णुतवन्तः भवतु इति रूपाणि अतः एकमेव रूपम् ऊर्णुत्वा ऊर्णुधातोः त्वा प्रत्ययान्तरूपम् अत्र एतदेव ज्ञातव्यं किं तत् अदादि ऊर्णुधातोः सेट् आदधातुक प्रत्यये परे नित्वं विकल्प्यते सेट् आदधातुक प्रत्यये परे नित्वं विकल्प्यते इत्युक्ते किं नित्वात् अङ्गकारिणा भवति विकल्पेन नित्वम् इति उक्तत्वात् अङ्गकार्यम् अन्यरूपमपि अस्ति तत्र अङ्गकार्यमपि भवति यद्यपि ङित् भवति तथापि अङ्गकार्यं भवति एव न भवति विकल्पेन ङित् ङित्वपक्षे अङ्गकार्यं न भवति अङितपक्षे अङ्गकार्यं भवति एव किल ऊर्णु प्लस् इतुम् अङ्गकार्यं भवति एव ङित्वं विकल्प्यते अंडर्स्टैंड yes okay भवतु then next rule एते सर्वे किम् अतिदेश नियमाः पश्यतु प्रथम अतिदेश गाङ् पुटादिभ्यः परे अङ्नितः प्रत्ययाः ङितः भवन्ति ङित्वं ङित्व अतिदेशः उदादिविज् धातोः परे सेट् प्रत्ययः ङित्वत् भवति अनन्तरं व्यच् धातुः कुटादिवत् भवति वार्तिकेन व्यच् धातोः परः अस् भिन्नः प्रत्ययः भवति चेत् ङित्वत् भवति तदनन्तरम् अदादि ऊर्णधातोः विषये तत्र किमुक्तम् आदधातुक प्रत्यये परे सेट् आदधातुक प्रत्यये प्रत्ययः विकल्पेन ङित्वं प्राप्यते अवगम्यते यस् इदानीं पंचम अतिदेशः त्वाप्रत्यय विषये एतत् सूत्रम् इत्युक्ते अतिदेशः नियमः मुख्यनियमः न त्वा सेट् इति सूत्रम्
त्वा प्रत्यय विषये अस्य सूत्रस्य प्रसक्तिः भवति। अतः न त्वा सेट्, न त्वा सेट्, न त्वा सेट् इत्युक्ते किं? 1 to 28 चिन्तयामि। 1 to 28 must be 18. न त्वा सेट्, सेट् सेट् त्वा प्रत्यय, सेट् त्वा प्रत्ययस्य इत्युक्ते यः धातुः सेट् धातुः, अतः एव त्वा इति वलादि प्रत्ययस्य इटः भवति। सेट् त्वा प्रत्ययः कित्वम् अस्ति किल, अकारः इत्वर्णः, अतः कित्वात् अङ्गकार्यं नास्ति। न भवति। सेट् त्वा प्रत्ययः कित् न भवति, कित् न भवति इत्युक्ते किम्? सेट् त्वा प्रत्ययः कित् न भवति, अङ्गकार्यं भवति, अङ्गकार्यं भवति। यदि धातोः अन्ते इक्वर्णः अस्ति अथवा उपधा ह्रस्व इक्वर्णः, तर्हि अङ्गकार्यं भवति एव। तदेव सेट् त्वा कित् न भवति। उदाहरणं चिन्तयामि, पूर्वमेव दृष्टम्। पूर्वम् उदाहरणं दृष्टं भवतु, तथापि एकम् उदाहरणं वदामि। 1 to 18 किल, न त्वा सेट्, तत्र किम् उदाहरणम् उक्तं द्रष्टव्यम्। पश्यतु, उदाहरणार्थं दिव् धातुः अस्ति। दिव् धातुः सेट् वा निट् वा? दिव् धातुः अथवा वृत् धातुः। दिव् धातुः वकारान्त धातुः, सेट् वा निट् वा? वदतु। सेट् एव। कथं सेट्? सेट् अत्र आवल्यां यनन्त इत्युक्ते अन्तस्थवर्णान्त धातवः न सन्ति एव। पश्यतु, अत्र मकारान्त धातुः अस्ति, अनन्तरं किम् अस्ति? शकारान्तः, शाशासाः। यन् वर्णान्त धातुः अस्ति वा? अत्र न उक्तम्। अतः सर्वे अन्तस्थवर्णान्त धातवः सेट् एव किल? yes or no? All the dhatus ending with semi vowels have to be set only. Therefore div dhatu set, you can easily note. Therefore div plus twa, kitvat, upada varnah कः? दि। तस्य अङ्गकार्यं भवति वा? सामान्येन न भवति, किन्तु अत्र धातुः सेट् धातुः, प्रत्ययः वलादि प्रत्ययः, सेट् इटमं कृत्वा सेट् वलादि प्रत्ययः, सेट् त्वा प्रत्ययस्य स्पेसिफिकली त्वा प्रत्यय, विशेषेण त्वा प्रत्ययः यदा सेट् इटः भवति तर्हि तस्य कित्वं न भवति, कित्वं निषेधः भवति। अतः उपदा ह्रस्व इक् उपदायाः गुणाङ्गकार्यं भवति एव। तेन देवित्वा इति रूपम् अङ्गकार्यं कृत्वा देव प्लस् इत्वा देवित्वा इति रूपम्। अंडर्स्टाण्ड्? न त्वा सेट्, स्मरणीयम् एतत्। तद्वत् एव अन्य धातुः। उदाहरणार्थं पश्यतु, वृत् धातुः अस्ति। वृत् प्लस् त्वा, तकारान्त धातुः सेट् धातुः एव। वर्तितुम् इति रूपं, तुमनन्तरूपं सेट् एव। वृत् प्लस् त्वा इत्वा इटः भवति, सेट् त्वा प्रत्ययः, अतः कित्वं निषिध्यते। उपदा ह्रस्व ऋकारस्य अङ्गकार्यं कृत्वा तेन रूपं किं? वर्तित्वा इति रूपम्। अंडर्स्टाण्ड्? न त्वा सेट्, एतद् कर्तव्यं। न त्वा सेट्। डौट् अस्ति वा? नास्ति। Okay. Then next point,
All these points I am listing out, but you have to remember, and then application will come. That's why I'm not doing Twa alone, just for relaxation. Pumananta also. Now, एकं सूत्रमस्ति तत्र एव 1-2 सेक्शन मध्ये मृड मृड मृद गुद कुश क्लिश वद वसः त्वा तत्र एव अस्ति 1-2 सेक्शन इज अतिदेश अतिदेशः तत्र अतिदेशः तत्र उक्ताः एक्सटेंशन 1-2-7 मृड मृद गुद कुश क्लिश देन एते ये धातवः तत्र उक्ताः मृड मृद गुद कुश क्लिश वद वसः त्वा प्रत्ययः एतेभ्यः धातुभ्यः त्वा प्रत्ययः अत्र पश्यतु पूर्वं किम् उक्तम् सेट् त्वा प्रत्ययः कितना भवति अत्र उदाहरणार्थं मृड् धातुः अस्ति पश्यतु मृड् इति कश्चन धातुः अस्ति मृड् धातुः सेट् धातुः मृड् प्लस् त्वा धातुः सेट् धातुः सेट् अनिट् इति पश्यतु आवलिं पश्यतु तत्र उक्तम् अस्ति तत्र आवल्यां नास्ति मृड् डकारान्त धातुः तत्र नास्ति अतः सेट् तेन मृड् प्लस् त्वा किं रूपम् उपधावर्णः ऋकारः कित्वं निषिध्यते पूर्वेण नियमेन किल अतः मर्डित्वा इति रूपं किल किन्तु अत्र एतेभ्यः धातुभ्यः त्वा प्रत्ययस्य कित्वं भवति एव त्वा प्रत्ययस्य कित्वं भवति एव अतः मृडित्वा इति इदानीं पश्यतु मृड मृद वस इति एतेभ्यः धातुभ्यः त्वा प्रत्ययस्य कित्वं भवति एव इत्युक्ते एतान् धातून् विहाय अन्य धातोः विषये एव सेट् त्वा प्रत्ययः कितना भवति अवगम्यते understand excepting the dhatus which are listed here other dhatus alone other than these dhatus alone will enjoy the kitvam will be lifted otherwise kitvam will be restriction of kitvam will be there therefore mid plus tva mriditva tadvateva mrid dhatoh roopam मुदित्वा मृद मृदित्वा मृद धातुः अस्ति सेट् धातुः तस्य रूपं मृदित्वा राइट अंडरस्टैंड देन किम् अस्ति अनन्तरं गुद् धातोः रूपं न तु गोदित्वा किं गुदित्वा अनन्तरं किम् अस्ति गुद् कुश् धातु तस्य रूपं कुशित्वा अनन्तरं किम् अस्ति कुश् क्लिश वद वस क्लिश् धातुः क्लिश् प्लस् त्वा रूपं वदतु तत्र सेट् देव किल क्लिशित्वा चिन्तयामि वेट् धातुः क्लिश् धातुः पश्यतु चकारान्त
धातुः अत्र अस्ति वा? पश्यतु, क्लिश् अस्ति वा? सेट् वा निट् वा? भवतु, वदतु। शकारान्त धातोः कृष् दंश् दिश् दृश् बृश् रिश् रुश् लिश् लिश् नास्ति स्पृश्। कुत्र अस्ति क्लिश्? नास्ति। नास्ति अतः क्लिश् धातुः सेट्, सेट् किन्तु वेट् विकल्पेन इट् आगमा भवति। कथं भवति? क्लिश् धातुः पश्यतु, धातुः फिफ्थ पॉइंट, आफ्टर द क्लिश् धातु प्रत्ययस्त्वा तवतु ऑप्शनली इट् आगमः भवति प्रत्ययस्य, राइट? अतः क्लिश् धातोः रूपद्वयम् अस्ति। इट् आगमे कृते एकं रूपम्, अनिट् इति कृत्वा अन्य रूपम्। यदि धातुः अनिट् पक्षे किं रूपम्? तत्र क्लिश् प्लस क्लिष्ट्वा शकारस्य मूर्धन्य सकार क्लिश् अनन्तरं ष्टुत्वं कृत्वा क्लिष्ट्वा इति अन्य रूपम् अस्ति। क्लिष्ट्वा क्लेशः किल। देन् व्हाट इज द नेक्स्ट वन? वद वदित्वा, वद धातुः वदित्वा इति रूपं। देन् वस प्लस वस् धातु, वस् धातोः रूपं किम्? उषित्वा उषित्वा, वेरी गुड। वस् धातोः रूपम् उषित्वा। वद आल्सो सम्प्रसारणम् ओन्ली, नाट् वदित्वा, क्षम्यतां। वद इस् यजादि अन्तर्गणे वर्तते, यजादीनां उदित्वा इट् इस्। दिस् इस् आल्सो उषित्वा, किन्तु धातुः वस् धातोः सकारः सकारस्यापि षत्वं भवति यदि पूर्वः इन् आर्कु भवति। अतः उषित्वा स्पेशल केस। वस् धातु, शास् धातु, गस्ल धातु, सकार अपदान्त सकारस्य प्रत्ययसकारस्य आदेशसकारस्य षत्वं भवति। कदा भवति? इन् आर्कु पूर्वः भवति चेत्, पूर्वः भवति। अतः मध्ये नुम् शर् विसर्गः इति एतयोः एकः भवति अथवा नास्ति। व्यवधानं वर्णाः अपि भवति एकस्य एव। नुम् शर् विसर्जनीयः भवतु, तेषु एकः। व्यवधानं विना यत् इन् अर्कु पूर्वः भवति चेत् व्यवधानवर्णः नुम् अथवा शर् अथवा विसर्गः भवति, तर्हि अपदान्तसकारस्य अथवा अपदान्तसकार प्रत्ययसकारस्य अथवा आदेशसकारस्य सः सकारः यदि अपदान्ते तिष्ठति तस्य षत्वं भवति। तदेव नियमः, सामान्य नियमः षत्व कृते। किन्तु विशेषसूत्रमस्ति। वस् धातुः तथा गस्ल धातुः, शास् धातुः, एतेभ्यः धातुभ्यः एव सकारः दृश्यते, तस्यापि षत्वं भवति। कदा भवति? इन् कु, इन् वर्णः, इन् पूर्व सकारः अथवा कवर्ग पूर्व। अत्र वकारः अस्ति, न तु इन् वर्णः, किन्तु सम्प्रसारणं कृत्वा उस् भवति। वर्णः कुत्र अस्ति? इन् प्रत्याहारे अस्ति, अतः षत्वं भवति उषित्वा। अवगम्यते? यस् भवतु। देन् नेक्स्ट वन, नंबर 7, सप्तम अतिदेश नियमः। तत्र 1 to 8 सूत्रं। सन् प्रत्ययानां कृते, त्वा प्रत्ययानां कृते च तत्र केचित् धातवः सन्ति। पश्यतु, रुद, विद, मुष, ग्रही, स्वपि, प्रच्छः। ग्रही, स्वपि, प्रच्छः एते सम्प्रसारण धातवः। संश्च, संश्च इत्युक्ते सन् प्रत्यय, सन् इति प्रत्ययः अस्ति। चिन्ता मास्तु, अस्माकं कृते इदं न आवश्यकं। तत् चकारात् त्वा प्रत्यये च। एतेभ्यः धातुभ्यः
रुद विद मुष ग्रही स्वपि प्रच्छ प्रच्छ इति एतेभ्यः धातुभ्यः किं भवति परः सन् प्रत्ययः भवतु अथवा त्वा प्रत्ययः सन् सन् तथा त्वा चकारात् त्वा प्रत्ययः भी सन् सन् प्रत्ययस्य त्वा प्रत्ययस्य च सन् प्रत्ययस्य च त्वा प्रत्ययस्य कित्वं भवति कित्वं भवति एव रुद उपधावर्णः ऋकारः उकारः तस्य अङ्गकार्यं भवति वा न भवति रो न भवति कित्वं न रुद भवति। विद मुष ग्रही एते सन् प्रत्यये सन् एतेभ्यः परः सन् प्रत्ययः वा त्वा प्रत्ययः कित्वं भवति एव इत्युक्ते न त्वा सेट् इति उक्तं किल अङ्गकारेण भवति। तेन कित्वं न भवति इति उक्तं तद् न भवति एतेभ्यः एतेषां धातूनां अङ्गकारि न भवति एतेषां धातु एते सर्वे सम्प्रसारण धातु अतः सम्प्रसारणं भवति एव कित् प्रत्यये परे कित्वम् अस्ति एव किल अतः सम्प्रसारणं भवति एव यदि कित्वं नास्ति तर्हि सम्प्रसारणं न भवति एते सर्वे सम्प्रसारण धातवः गृही स्वपि प्रच् कदा सम्प्रसारणं भवति कित् प्रत्यये परे अथवा नित् प्रत्यये परे कित्वं नास्ति चेत् सम्प्रसारणं न भवति किन्तु अतः कित्वम् अस्ति एव प्रत्ययस्य अतः सम्प्रसारणं भवति एव उदाहरणं पश्यतु अत्र रुद् धातुः रुद् प्लस् त्वा धातुः सेट् वा अनिट् वा दकारान्त धातुः तत्र आवलिं पश्यतु रुद् प्लस् त्वा अस्ति। दकारान्त धातुः तत्र उक्तं दकारान्त रुद् धातुः अस्ति वा अद् क्षुद् किद् छिद् तुद् नुद् तत्र रुद् नास्ति अस्ति। अतः रुद् प्लस् त्वा रुद् प्लस् इत्वा सेट् त्वा प्रत्ययस्य कित्वं यत् विकल्प्यते तस्य निषेधः कृतः अतः कित्वं भवति एव तेन उपदा उकारस्य अङ्गकारि न भवति तेन रुदित्वा एव रुदित्वा क्रयिङ् रुदित्वा ओके I will make it like this one line तद्वत् विद् मुष ग्रही विद् धातुः तस्यापि किं रूपं विदित्वा यः आत्मानम् अविदित्वा अस्मान् लोकान् प्रैति सः कृपणः बृहदारण्यकोपनिषदि एतद् वाक्यमस्ति किल विदित्वा It is न given as विदित्वा anit. which one is on it With धातु आवल्याम् अस्ति। कस्मिन् गणे वर्तते विद् धातु तु पञ्च गणेषु विद् धातुः पञ्चगणेषु अस्ति विद् धातु विद् लाभे विद् विद्लु तुदादिगणे अपि अस्ति विद् ज्ञाने अदादिगणे अपि अस्ति रुदादिगणे अपि अस्ति चुरादिगणे अपि अस्ति विद् ज्ञाने इति अदादिगणे सेट् एव विद् ज्ञाने किल therefore with plus itva viditva having known then musha steye to steal na to moshitva mush plus tva kitvam bhavati eva moshitva right moshitva चिन्तयामि मूषकः शब्दः अपि
अस्मदातोः भवति भवतु मुषित्वा रैट् मुषुस्तेये अनन्तरं किम् अस्ति ग्रहि ग्रग् धातु सम्प्रसारण धातु किति ङिति प्रत्यये परे यदि कित्वं नास्ति तर्हि सम्प्रसारणं न भवति अतः एव कित्वम् अस्ति कित्वं भवति एव सम्प्रसारणं कृत्वा सेट् धातु एव ग्रग् धातु गृ भवति गृहीत्वा ईट् आगमपि भवति अत्र एतदपि स्मर्तव्यम् ईत्वा ईट् आगमः भवति गृहीत्वा न तु गृहीत्वा तत्र विशेष ईट् आगमः अस्ति तदपि निष्ठायां निष्ठाप्रक्रियायाम् अस्माभिः दृष्टं कुत्र अस्ति गृहीत्वा गृहीत्वा ईट् कुत्रापि अस्ति कुत्र अस्ति इति द्रष्टव्यं गृहीत्वा इति ईट् आगमः प्रदादिभ्यश्च आदितश्च वकारान्त रेफान्त धातूनां हलि परे. No, not that. But this is a special rule. For dhatu ईट् आगमः भवति. Okay, कुत्रचित् अस्ति कुत्र अस्ति द्रष्टव्यम्. Okay, let us see here. Either in that document or in this document. Atrapi nasti. But I have done all the forms of Nishtha on file, on document is there. There I would have mentioned. This is Yes, sir. special. Eat ahama will come for this dhatu. Okay. Putrapi uktam, putra iti. You can check the Nishtha. Another file is Itta Vyavastha. Vyavastha, this is It Vyavastha. Okay. It's okay, where just I find out. So you can note. Girhitva iti rupam. Okay. So gragdatoho krite Girhitva iti rupam. It must be done in our documents somewhere. Drashtabhyam bhavatu. Then Sutram Darshami Pashyatu 37. Gragaha ityukte grag dhatu aliti lit lakaram varjagitva आदधातुकस्य वलादि आदधातुकस्य यः इट् आगमः भवति तस्य दीर्घः दृश्यते किल दीर्घः दीर्घः भवति ततो इट् आगमः ईट् भवति इट् आगमस्य ई दीर्घः आदेशः इट् आगमं कृत्वा तस्य दीर्घत्वं करणीयं तेन गृहीत्वा इति रूपम् ओके प्लीज नोट अत्र ईट् आगमः विशेष सूत्रमस्ति 7 to 37. Yes, 7 to 37. 7 to section is Ittagama section. 7 to 35 is the center sutra. Whatever is said before negates it. Whatever is said after that, it is ordained optionally. 7 to 35. Adadatuka pratyasya valadi adadatuka pratyasya it agamaha bhavati. Center sutra it is.
Okay, भवतु. Then swap plus swap धातुः स्वप्न सुषुप्ति swap plus त्वा तत्रापि संप्रसरण धातुः अथवा वकारस्य संप्रसरणं कृत्वा सुप् प्लस त्वा सुपित्वा अथवा स्वप्त्वा धातुः अथवा शब्दातुः अनिट् धातुः अतः इट्टागमः न भवति एव. इट्टः भवति वा न भवति तेन रूपं किं तद् एतावदेव पृच् धातुः अपि तेन सुप्त्वा इति एव रूपम्. तद्वत् प्रच् धातोः अपि रूपं प्रच् तस्य संप्रसारणं कृत्वा पृच् इति रूपं पृच् प्लस् त्वा अनिट् धातुः एव किं रूपं चकारान्त धातुः तस्य षत्वादेशः अनन्तरं ष्टुत्वं तेन पृष्ट्वा इति रूपम्. ओके, understand? So now the question comes, why swap dhatu and prach dhatu, they are anyway anit only. Why they are mentioned? It is mentioned not for the sake of twa, it is mentioned for the sake of sun in this sutra, which we don't know, therefore don't worry about it. Sananta krute atra uktam. Not for twa. Twa pratyaya, this is not required for twa at all. Therefore it is anyway it is anit dhatuh. चेत् धातोः विषये अत्र चर्चा भवति. स्वप् धातुः तथा प्रच् धातुः अनिट् एव. So why should we discuss? It is there because सूत्रे सन् प्रत्ययस्यापि उक्तत्वात् सन् प्रत्यय विषयाणां कृते तत्र स्वप् धातुः प्रच् धातुः स्वपि प्रच्छयोः सन्नर्थं ग्रहणम् इति वाक्यमस्ति काशिकायां. It is these two dhatus are for the sake of sun. Don't worry, we are not interested. Okay. Fine. Then some more are there. I think we will see. How many are there? 1, 2, 3, 4, 5. So all will be, last one will be little difficult also. Not difficult. It will take time. We will see. Let's see in the next class. We'll stop here. You have to go through, remember what is learnt. Otherwise, everything will look new every time. Okay, every time it will look new only. So please go through the document and the video also. At least this document, the points you can note in English. If you want, you can write it. Remember this. So we'll stop here. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om. Dhanyavadah. Dhanyavadah. Dhanyavadah, Guruji. I will send this document. Please go to